रमेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। अहम कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालय पक्षतः आयोजिते अस्मिन् व्याख्याने वक्ता रूपेण दृश्य श्रव्य काव्य विचारः इत्यस्मिन् विषये किमपि वक्तुकामः। तत्र यथा सूचना मया प्राप्ता यद विद्यावारिधि प्रवेश कार्ये ये संलग्नाः वर्तन्ते विद्यावारिधि छात्राः तेषां कृते इदं व्याख्यानं वर्तते। अतः विषयस्य भूमिका विषयस्य विस्तारं विना अहं साक्षात् मुख्यं विषयं प्रति आगच्छामि। वस्तुतः विषयः वर्तते दृश्य श्रव्य काव्य विचार। आप्रथमं विचारणीयः विषयः वर्तते काव्यं। किं काव्यमिति? यतोहि दृश्यता श्रव्यता च काव्यस्य एव प्रतिपादनीया वर्तते। अतः आप्रथमं किं काव्यमिति विचारयामः। तत्र शास्त्रकारैः विभिन्नैः काव्यविषये विभिन्नाः पक्षाः दत्ताः। तत्र कैश्चित् काव्यकारैः शास्त्रकारैः शब्दः काव्यं, कैश्चित् अर्थः काव्यं, कैश्चित् वाक्यं काव्यमिति त्रिधा काव्यस्य लक्षण विषये निगदितं वर्तते। तत्र अग्निपुराणे उक्तमस्ति संक्षेपात् वाक्यमिष्टार्थ व्यवच्छिन्ना पदावली। व्यवच्छिन्ना पदावली काव्यमस्ति। पदावली पदानाम् अवली काव्यं वर्तते। तत्र पद शब्देन शब्दार्थ समूहः एव गृह्यते। अनन्तरं दण्डिना प्रोक्तं वर्तते शरीरं तावदिष्टार्थ व्यवच्छिन्ना पदावली। एतेनापि इष्टार्थ व्यवच्छिन्ना पदावली काव्यम् उक्तमस्ति। रुद्रटः कथयति ननु शब्दार्थौ काव्यम्। शब्दश्च अर्थश्च शब्दार्थौ तादृशौ शब्दार्थौ काव्यम्। अत्र सामान्य रूपेण शब्दार्थौ काव्यं काव्यरूपेण स्वीकृतम् आचार्येण। आचार्यः वामनः कथयति काव्य शब्दोऽयं गुणालंकार संस्कृतयोः शब्दार्थयोर्वर्तते। एतेन आचार्येण शब्दार्थ पदे किंचिदिव विशेषणं योजितं गुणालंकार संस्कृतयोः शब्दार्थयोः काव्य शब्दोऽयं दृश्यते। नाम शब्दार्थयोः गुणालंकार युक्तता संस्कृतता अपि अपेक्षिता इति। भोजराजः कथयति निर्दोषं गुणवत् काव्यम् अलंकारैरलंकृतम्। अलंकारैः अलंकृतं निर्दोषं गुणवत् यत् तत् काव्यमस्ति इति। अथ एतेषां समेषां काव्यलक्षणानां कश्चन परिष्कृतः भावः आचार्येण मम्मटेन स्वकाव्य प्रकाशे निगदितम्।
तददोषौ शब्दार्थौ सगुणावनलंकृति पुनः क्वापि। आचार्य मम्मटकृत काव्यलक्षणं सर्वेषु विद्वत्सु विशिष्ट रूपेण आद्रियते गृह्यते। एतस्यैव व्याख्यानं प्रायः उचितं भवति। तत्र एषः कथयति यद् अदोषौ सगुणावनलंकृति शब्दार्थौ काव्यमिति। सगुणौ अदोषौ सगुणौ क्वचिद् अनलंकृति शब्दार्थौ तत् काव्यमिति। तर्हि अदोषौ नाम दोषरहितौ, दोषरहितौ शब्दार्थौ काव्यम् इति भावः। पुनः सगुणौ शब्दार्थौ काव्यम् इति भावः। गुणेन युक्तौ शब्दे अपि गुणता स्यात्, अर्थेपि गुणता स्यात्, तादृशौ सगुणौ शब्दार्थौ काव्यम्। अनलंकृति पुनः क्वापि। अनलंकृति नाम अलंकार रहितता। अत्र नय समासस्य प्रयोगः कर्तुं शक्यते। यद् यदि अलंकारः स्यात्, शब्दालंकारो वा स्यात्, अर्थालंकारो वा स्यात्, तर्हि उचितमेव। किन्तु अलंकाराभावे अपि शब्दार्थौ काव्यं नाम तादृशौ शब्दार्थौ यत्र अलंकारता न स्यात् किन्तु अदोषता च स्यात्, तादृशौ शब्दार्थौ काव्यम् इति तस्य भावः। अनन्तरं पंडितराजः जगन्नाथः कथयति रमणीयार्थ प्रतिपादकः शब्दः काव्यं। शब्दः काव्यं कथयति। यथा आचार्येण उक्तं यत् अदोषौ सगुणौ अनलंकृति पुनः क्वापि शब्दार्थौ काव्यं, तथैव एषः कथयति शब्दः काव्यमिति। वस्तुतः आचार्यैः येषु लक्षणेषु सार रूपेण एकता एव वर्तते, किन्तु लक्षणेषु विभिन्नता दृश्यते। अत्र पंडितराजः जगन्नाथः यः कथयति यद् शब्दः काव्यं, तत्रापि आचार्येण रमणीयार्थ प्रतिपादकता उक्ता एव, नाम अर्थस्य प्राधान्यम् उक्तम्। रमणीयस्य अर्थस्य प्रतिपादकः यः शब्दः, तादृशः रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इति। अत्रापि अर्थता आगता एव, अतः रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इत्यत्रापि शब्दार्थौ युक्तौ वर्तेते। अनन्तरम् आचार्य विश्वनाथः कथयति वाक्यं रसात्मकं काव्यम्। अत्र तेन वाक्यं काव्यमिति उक्तम्। एतदेव ध्यातव्यं भवति यद् आचार्येण मम्मटेन मुख्यरूपेण शब्दार्थौ काव्यमुक्तम्, पंडितराजेन जगन्नाथेन शब्दः काव्यमुक्तम्, आचार्येण विश्वनाथेन वाक्यं काव्यम् इति उक्तम्। अत्रापि एषः सामान्यं वाक्यं काव्यरूपेण रसात्मकं वाक्यं काव्यं। रस आत्मनि वर्तते, तादृशं यद् वाक्यं तद् वाक्यं काव्यं भवति इति भावः। अथ आचार्यः जयदेवः स्वकीये चन्द्रालोके कथयति
कथयति, विस्तृत रूपेण कथयति, निर्दोषा लक्षणवती सरीतिर्गुणभूषणा सालंकार रसानेक वृत्तिर्वाक्काव्यनाम भाग। विशद रूपेण व्याख्यानम् एषः करोति। तर्हि अस्माभिः प्रमुख रूपेण त्रयाणाम् आचार्याणां काव्य लक्षणं दृष्टम्। आचार्य मम्मटस्य तद्दोषौ शब्दार्थौ सगुणावर्णनं कृति पुनः क्वापि। पंडित राजः जगन्नाथः कथयति रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इति। विश्वनाथः कथयति वाक्यं रसात्मकं काव्यम् इति। तर्हि एतद् काव्यं जातं। शब्दः काव्यम्, अर्थः काव्यम्, शब्दार्थौ काव्यं, वाक्यं काव्यम् इति। यथा पूर्वतनैः आचार्यैः पदावली शरीरं तावदिष्टार्थ विविच्छिन्ना पदावली दंडी दंडिना यत् प्रोक्तं तत् शब्दः काव्यम्, अर्थः काव्यं, वाक्यं काव्यमिति। अथ एतस्य काव्यस्य भेदाः भवन्ति। दृश्यं तत्राभिधेयं तद्रूपारोपात् रूपकम् इति। आचार्यः विश्वनाथः स्वकीये साहित्य दर्पणे षष्ठे परिच्छेदे अस्य काव्यस्य विशद रूपेण व्याख्यानं करोति, रूपकाणाम् उपरूपकाणां व्याख्यानं करोति। तत्र एतस्य काव्यस्य प्रमुख रूपेण स्वरूप भेदान् यदि पश्यामः तत्र दृश्य काव्यं श्रव्य काव्यं भवति। काव्यस्य यदि स्वरूपतः भेदान् पश्यामस्तदा दृश्य काव्यं श्रव्य काव्यमिति भेदद्वयं भवति। दृश्य काव्यं नाम किम्? दृश्य काव्यं नाम यस्य काव्यस्य चर्मचक्षुभ्यां दर्शनं कर्तुं शक्यते अभिनयादि माध्यमेन, तादृशं काव्यं दृश्य काव्यं भवति। यथा नाटकानि, अभिज्ञानशाकुन्तलम् इत्यादयः। श्रव्य काव्यं तु यद् श्रव्यमात्रं भवति, नाम तत्र तस्य कवेः या प्रतिभा वर्तते, वर्णन प्रतिभा, तस्याः वर्णन प्रतिभायाः दर्शनं वर्णना शक्त्या, वर्णना माध्यमेन अस्माभिः दृश्यते। तद् श्रव्यं काव्यं। श्रव्य काव्येषु प्रबंध काव्यं, मुक्तक काव्यं, महाकाव्यं, खंडकाव्यम् इत्यादयः आगच्छन्ति। तर्हि दृश्य काव्यस्य यः विस्तारः वर्तते सविस्तारः अधिको वर्तते, नाम तस्य भेद प्रभेदाः अधिकाः भवन्ति वर्तन्ते। श्रव्य काव्यं तु यथा मया उक्तं प्रबंध काव्यं भवति। प्रबंध नाम कश्चन कस्यचित् विशिष्टस्य वर्णनस्य विभिन्न शास्त्रीय माध्यमेन तस्मिन् प्रबंध काव्ये महाकाव्यं, खंडकाव्यम् इत्यादयः आगच्छन्ति। आचार्येण विश्वनाथेन स्वकीये साहित्य दर्पणे महाकाव्यस्य भेदाः वर्णिताः, तस्य प्रसंगानुसारं विशिष्टं वर्णनं कृतं वर्तते। तदेकवारं पश्यामः।
स कथयति यद् महाकाव्ये कश्चन विशिष्टः नायकः भवति, तत्र शृङ्गाररसः अथवा शान्तरसः तस्य प्रधानं रसः भवति। खण्डकाव्यं तु यत्र काचिद् विशिष्टा कथा न भवति, अपितु काचिद् काल्पनिकी कथा भवति। अनन्तरं तत्र तस्मिन् खण्डकाव्ये सर्गाणां नियमनं न भवति। यथा महाकाव्येषु 8 सर्गाः तु नाम सुनिश्चिताः एव भवेदेव, किन्तु अत्र खण्डकाव्ये मुक्तकाव्ये सर्गाणां नियमनं न भवति। यथा अस्माकं वर्तते कि मेघदूतं वर्तते, काल्पनिकी कथा वर्तते, तस्याः कथायाः विस्तारः तावदेव वर्तते। अनन्तरं महाकाव्येषु रघुवंश महाकाव्यं वर्तते, तत्र एकस्य विशिष्टस्य प्रकरणस्य वर्णनं तत्र भवति रामादीनां। तस्मिन् विशिष्टे वर्णने अथवा मुख्यायां कथायाम् एव अवान्तराः कथाः वर्णिताः भवन्ति। तद् महाकाव्य खण्डकाव्योः अंगता भवति श्रव्यकाव्यस्य। दृश्यकाव्यं तु अतीव विस्तृतं भवति। यथा मया उक्तं, रूपक दृश्यकाव्यस्य एव अपरं नाम रूपकं वर्तते। दृश्यकाव्यस्य एव अपरं नाम रूपककाव्यं वर्तते, रूपकं वर्तते। तस्य हेतुः कारणमपि आचार्येण साहित्यदर्पणे प्रोक्तं। स कथयति दृश्यं तत्राभिधेयम्। दृश्यं नाम दृश्यकाव्यं, तत्र नाम तस्मिन् काव्ये दृश्यं यत् काव्यमस्ति तत् अभिधेयम्। अभिधेयं नाम अभिनय योग्यं भवति। अभिनयद्वारा तस्य दृश्यकाव्यस्य वर्णनं, तस्य दृश्यकाव्यस्य प्रस्तुतिः भवति। तस्यैव अपरं नाम रूपकं। तत् किमर्थमिति तद्रूपारोपात्। तद्रूपस्य नाम यद् रूपं तस्मिन् काव्ये वर्णितं वर्तते, अथवा येन रूपेण येन स्वरूपेण काव्ये तद् वर्णितं वर्तते। यथा नाटकेषु संवादाः भवन्ति, संवादानां मध्यांतरेषु पद्यानि भवन्ति, वर्णना पद्यानि भवन्ति, अथवा अर्थान्तरन्यास अलंकार युक्तानि पद्यानि भवन्ति। तर्हि येन स्वरूपेण येन रूपेण तस्मिन् काव्ये सा कथा वर्णिता, तद् वर्णनं वर्णितं तेनैव माध्यमेन, तेनैव स्वरूपेण, तेनैव रूपेण तद् दर्शकाणां प्रेक्षकाणां मध्ये रूपणीयं भवति, अभिनीयं भवति। एतस्माद् तद् रूपकम् उच्यते, तदृश्यकाव्यं रूपकम्। अतएव उक्तं तेन तद्रूपारोपात्, तद्रूप आरोपात्। यस्मिन् स्वरूपे तद् वर्णितं, तद् उक्तं, कथितं, तद् लिखितं काव्यं, तेनैव रूपेण तस्य आरोपः, अभिनयः भवति, भवितव्यं, भवेत्। एतस्मात् कारणात् तद् रूपकं भवति। एकहोरात्मके काले एव वर्णनीयं वर्तते, अतः अहं संक्षेपेणैव ये यानि 10 रूपकाणि वर्तते अथ च यानि 18 उपरूपकाणि सन्ति, तेषां केवलं नामोल्लेखं करोमि। तत्रापि आचार्येण विश्वनाथेन यद् नाटकं वर्तते तस्य नाटकस्य, यतोहि 10 रूपकेषु
नाटकस्य प्राधान्यं सर्वत्र दृश्यते। प्रायः नाटकानां बाहुल्यता अस्माकं काव्यपरम्परायां शास्त्रपरम्परायां वर्तते। अतः तस्य नाटकस्य विशिष्टं वर्णनं विशदं विवेचनम् आचार्येण कृतं वर्तते। अतः तानि 10 रूपकाणि भवन्ति। नाटकमथ प्रकरणं भाण व्यायोग समवकार डिमाः इहा मृगांक वीथ्यः प्रहसनमिति रूपकाणि 10। आचार्य कथयति यद् नाटकं प्रकरणं भाणः व्यायोगः समवकारः डिमः इहा मृगः अंकः वीथिः प्रहसनम् इति 10 रूपकाणि भवन्ति। एतेषां रूपकाणाम् आचार्येण एकैकशः वर्णनं कृतं वर्तते अत्र साहित्यदर्पणे। अतः यदि भवन्तः एतस्मिन् विषये विशदं विवेचनं विशदं वर्णनम् अध्येतुं यदि इच्छन्ति चेत् साहित्यदर्पणस्य 6ठः परिच्छेदः भवद्भिः पठितव्यः। अनन्तरं यानि रूपकाणि सन्ति तेषाम् एव 18 भेदाः सन्ति उपरूपकाणां। तेषां नामानि वदामि। नाटिका त्रोटनं गोष्ठी सट्टकं नाट्यरासकं प्रस्थानोल्लापकाव्यानि प्रेङ्खणं रासकं तथा संलापकं श्रीगदितं शिल्पकं च विलासिता दुर्मल्लिका प्रकरणी हल्लीशो भाणिकेति च 18 प्राहुरूपकाणि मनीषिणः विना विशेषं सर्वेषां लक्ष्मनाटकमन्वतन्। कथयति यथा मया उक्तं यानि नाटकानि सन्ति तेषु ये अवान्तर भेदाः सन्ति अथवा यथा नाटके एव अथवा नाटकलक्षणे एव विभिन्नानि अंगानि भवन्ति तस्य नाटकस्य रसादीनामपि यत्रैव उल्लेखः भवति। यथा पूर्वमेव उक्तं यद् महाकाव्येषु शृङ्गारः रसः मुख्यः शान्तो रसो वा मुख्यो भवति। अनन्तरं प्रायः नाटकेषु शृङ्गारः रसः एव मुख्यः भवति। क्वचिद् नाटकेषु शान्तरसस्य अनन्तरं करुणरसस्यापि प्राधान्यं दृश्यते। यथा उत्तररामचरिते आचार्यः करुणम् एव प्रधानरूपेण तस्मिन् नाटके दर्शयति। उत्तररामचरिते एको रसः करुण एव निमित्तभेदात् इति। किन्तु प्राधान्येन नाटकेषु शृङ्गारः एव मुख्यः रसः भवति। तत्र रसस्यापि उल्लेखः तेन कृतः। अंगभेदेषु तस्यापि चर्चा अस्माभिः विधास्यते सूक्ष्मरूपेण। यतोहि रसचर्चा विना काव्यसिद्धता न जायते। यतोहि रसस्य अनुभूतिः एव मुख्यं धर्म, मुख्यं कर्म, मुख्यः व्यापारः भवति दृश्यकाव्यस्य। तर्हि रसविषये आचार्यः कथयति यद् विभावानुभाव व्यभिचार संयोगाद् रसनिष्पत्तिः इति। विभाव अनुभाव व्यभिचारी भावानां संयोगेन रसस्य उत्पत्तिः भवति। वस्तुतः
अस्माकं जन्म कालतः एव प्रकृत्या अस्मासु सर्वेषु स्थायिनो रसाः भवन्ति। रतिर्हासश्च शोकश्च क्रोधोत्साहो भयं तथा जुगुप्सा विस्मयश्चेति स्थायी भावाः प्रकीर्तिताः। तर्हि एते स्थायी भावाः अस्माकं जन्मतः जन्मकालतः प्रकृत्या अस्मासु स्थिताः भवन्ति। एतस्मादेव कारणात् तेषां नामानि भवन्ति, तेषां नामानि स्थायी भाव रूपेण वर्णितानि भवन्ति। तर्हि अस्माकं जन्मतः अस्मासु स्थिताः ये स्थायी भावाः वर्तन्ते ते स्थायी भावाः एव रसरूपेण परिवर्तिताः भवन्ति। तेषां रसरूपेण स्थितिः परिवर्तिता भवति। तत्र कारणं भवति विभावः। विभावो नाम विभावः कारणविशेषः। नाम उद्यानं वर्तते, शृंगार रूपेण वदामि यत् शृंगाररसस्य कृते शृंगारस्य अस्माकं शरीरे ये स्थायी भाव रतिरूपः यः स्थायी भावः वर्तते, यः शृंगारस्य स्थायी भावः वर्तते, तादृशः शृंगारस्य रतिरूपः यः स्थायी भावः, रतिर्नाम अनुरागः, शृंगारस्य यः स्थायी भावः रतिः, तस्य कथं परिवर्तनं जायते शृंगार रूपेण, रतिरूपस्य स्थायी भावस्य शृंगार रूपे परिणतिः कथं जायते, तत्र कारणं भवति विभावः। विभावः नाम रतिरूपः यः स्थायी भावः तस्य कृते कारणं भवति काचिद् सौन्दर्यवती लावण्यवती काचिद् नायिका, उद्यानं वातावरणं मेघाच्छिन्नं भवेत्। यथा मेघदूते आचार्यः कथयति यत् मेघालोके भवति शिखनोऽप्यन्यथा वृत्ति चेतः। तर्हि मेघालोकः भवेत्, सर्वत्र रमणीयं वातावरणं भवेत्, वसन्तकालः भवेत्, अनुरागः तेन जागृतः जायेत। तर्हि विभावः नाम कारणम्। अस्माकं मध्ये रतिरूपः यः स्थायी भावः, तस्मिन् रतिरूपे स्थायी भावे यदि संयोगः भवति विभावस्य, नाम उद्यानादीनां लावण्यवती नायिकादीनां वसन्तकालादीनां मेघालोकादीनां, तदा तादृशः सः रतिरूपः स्थायी भावः शृंगार रूपेण परिणितो भवति। यदि अथ शृंगार रूपेण सह रतिरूपः स्थायी भावः परिणतः जातः, शृंगार रूपेण सह रतिरूपः स्थायी भावः परिणतः जातः इत्यस्य सुनिश्चितता कथं भवेत्, इत्यस्य ज्ञानं कथं भवेत्, तर्हि तदर्थं भवति अनुभावः। अनुभावो नाम कार्यम्। अनुभावो नाम कार्यं। सः रतिरूपः स्थायी भावः पूर्वं यदा आसीत् तदा सः शृंगार पुरुषः आसीत् न वा, शृंगार महिला आसीत् न वा इति ज्ञानं नासीत्। किन्तु यावत् पर्यन्तं सः रतिवान् सः पुरुषः स्वकीयं कार्यं नाम शारीरिकं कार्यं, लावण्यवतीं काचिन् नायिकां दृष्ट्वा सः स्मितं कुर्यात्, तस्य हृदये प्रेमोद्गारः जायेत, तस्य हृदये प्रफुल्लता जायेत, सः तां लावण्यवतीं नायिकां नाम किम् अपलकेन नेत्रेण पश्येत, एकात्म नेत्रेण पश्येत, तदा तस्य भावादिभिः व्यवहारादिभिः एतद् ज्ञातुं शक्यते यद्
अस्य पुरुषस्य यः रतिरूपः स्थायी भावः सः शृंगार रूपेण जागृतो भवति। करुणरसे यदा कमपि अत्यन्तं प्रियं जनं कष्टे दृष्ट्वा अथवा तस्य मृतिं दृष्ट्वा अश्रुधारा प्रवहेत, किं अस्माकं कंठः अवरुद्धः भवेत्, नाम विलापः भवेत्, तेन भवति यत् ओ एतस्य यः स्थायी भावः करुणस्य सः शोकः, शोकरूपः यः स्थायी भावः सः शोकरूपः स्थायी भावः अधुना करुणरसेन परिवर्तितो भवति। तर्हि तस्य शोकरूपस्य स्थायी भावस्य कारणं किम् आसीत्? कस्यचित् प्रियजनस्य मृतिः, मरणम्, अथवा कस्यचित् प्रियजनस्य कष्टः, तादृशः सः कारणं भवति शोकस्य। अनन्तरं तस्य रोदन विलापनादिभिः अस्माभिः ज्ञातुं शक्यते यद् अहो एतस्य यः शोकरूपस्थायी भावः सः शोकरूपस्थायी भावः अधुना करुणरसरूपेण परिवर्तितो भवति इति। अथ विभाव अनुभाव व्यभिचारी भावाः, व्यभिचारी भावाः ये भवन्ति ते सहायिनः भवन्ति। नाम विभावः कारणं भवति, अनुभावः कार्यं भवति, सहचारी भावाः सहकारिणः भवन्ति, नाम पोषकाः भवन्ति। नाम यथा शोकः भवति तस्मिन् शोके करुणरसे स्वेदादयः भवन्ति, अनन्तरं कंपनं शरीरे भवति, अनन्तरं अंगादीनां किं प्रक्षेपणं भवति, विलापादिषु अंगानां प्रक्षेपणं भवति, वक्षस्थलानाम् उत्पीडनं भवति। एतद् ये सहायिनः भवन्ति। बारंबारं सः इतस्ततः नेत्रभ्रमणं कृत्वा स्वकीयं प्रियं जनम् अन्वेषयति। एतादृशं यद् भवति तत् सहायिनः भवन्ति तस्य रसस्य। अथ दृश्यकाव्येषु यद् प्राधान्यं वर्तते दृश्यता अथा रसानुभूतिः, तदेव तत्र वर्णितं वर्तते। भवन्तः जानन्ति यद् रसानां संख्या 9 वर्तते। यथा मया उक्तं रतिर्हासश्च शोकश्च क्रोधोत्साहो भयं तथा जुगुप्सा विस्मयश्चेति स्थायी भावाः प्रकृताः। तर्हि एते स्थायी भावाः वर्तन्ते। अत्र आचार्येण मम्मटेन उक्तं यद् शान्तोपि नवमो रसः, शान्तोपि नवम रसरूपेण स्वीकृतो वर्तते। तर्हि विभावानुभाव व्यभिचार संयोगा दृश्य निष्पत्तिः। अत्र आचार्येण रसनिष्पत्ति विषये यः संयोग शब्दः वर्तते तस्यैव संयोग शब्दस्य विशदं विवेचनं कृतं वर्तते। तद् भवद्भिः सर्वैः अध्येतव्यं। कीदृशः सः संयोगः वर्तते? तिलतण्डुलवत् संयोगः वर्तते, अथवा नीरक्षीरवत् संयोगः वर्तते, अथवा एकात्मरूपेण द्विधात्मरूपेण कीदृशः सः संयोगः वर्तते येन संयोगेन तस्य स्थायी भावस्य रसरूपेण परिणतिः जायते। अधुना यद् श्रव्यं काव्यं वर्तते तस्य श्रव्य काव्यस्य मया उक्तमासीत् यद् महाकाव्यता खंडकाव्यता च वर्तते। दृश्य काव्ये यथा दृश्यस्य प्राधान्यता आसीत्, नाम कविना शास्त्र वस्तुतः कविना एव यत् येन कविना येन आचार्येण तद् दृश्यं काव्यं तद् नाटकं रचितं, तद् नाटकं येन माध्यमेन येन रूपेण येन स्वरूपेण तेन दर्शितं, तेनैव स्वरूपेण तस्य अभिनयादि माध्यमेन मंचनं, यतोहि तस्मिन्
नाटके तेन कविना तदपि लिखितं भवति, रचितं भवति यद् एतेन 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 माध्यमेन एतेन भावेन एषः संवादः क्रियते इति। नाम यथा अस्माकं चलचित्राणां यत् स्क्रिप्ट् भवति तद् स्क्रिप्ट् मध्ये कोष्टकादिषु तद् भावादीनामपि उल्लेखः विशेषतः कृतो भवति यद् एतेन भावेन एतस्य संवादस्य प्रस्तुतीकरणं करणीयं भवति। तर्हि तस्य दृश्यकाव्यस्य काव्यता तदेव सिद्ध्यति यदा येन स्वरूपेण तेन कविना तद् नाटकं रचितं संवादादि माध्यमेन, तेनैव माध्यमेन तेनैव स्वरूपेण तस्य मंचनं तस्य प्रदर्शनम् अभिनयादि माध्यमेन भवेत्। तथैव यद् महाकाव्यं खण्डकाव्यं भवति, यच्च श्रव्यकाव्यान्तर्गतं भवति, तद् श्रव्यकाव्येषु यद् शब्दलालिमा भवति, शब्दमाधुर्यम् अर्थगाम्भीर्यं चेत् भवति, शब्दगुणानाम् अर्थगुणानां यद् वर्णनं वर्तते तेनैव माध्यमेन तेन संवादमाध्यमेन तस्य वर्णनाशक्तेः दिव्यतया प्रभावेण श्रोतारः मंत्रमुग्धा भवन्ति। यथा यथा दण्डिः पदलालित्ये प्रसिद्धः भवति, तस्य पदलालित्यं श्रुत्वैव नाम तस्य अर्थज्ञानं सामान्यरूपेण तस्य अर्थज्ञानं स्याद्, विशदरूपेण तस्य अर्थज्ञानं न स्यात्, तथापि तस्य शब्दलालित्यं यद्वर्तते तद् शब्दलालित्यं श्रुत्वैव श्रोतारः श्रोतृजनः मंत्रमुग्धो भवति। यथा किम् एकम् अहम् उदाहरणं वक्तुकामः। तत्र दशकुमारचरिते एव स कथयति, तत्र वीरभटपटलोत्तर तुरंग कुंजर मकर भीषण सकल रिपुगण कटक जलनिधि भथन मंदरायमाण समुद्दंड भुदंडः पुरंदर पुरांग नवन विहरण परायण तरुण गणिका गणजेगी यमानया तिमानया शरदिंदु कुंद घनसार सारणी हार हार मृणाल मराल सुरगज नीर क्षीर गिरिशाट्टहास कैलाश काश नीकाश काश कांत्याभितः सुरभितः स्वरलोक शुरुचि रत्नायत वेखलाधरणी रमणी सौभाग्य भोग भाग्यवान अनवर्त याग दक्षिणा रक्षित शिष्ट विशिष्ट विद्या संभासुर भूसुर निकर राजहंसो नाम घनदर्प कंदर्प सौंदर्य सौंदर्य हृदय निर्वद्य रूपो भूवो भूव। तस्य राजहंसस्य राज्ञस्य राजहंसस्य वर्णनं सः करोति। तच्छ्रुत्वैव अस्माकं तस्य शब्दलालित्य माध्यमेन अस्माकं हृदयेषु तादृशी मुग्धता आगच्छति। तदेव तस्य श्रव्यकाव्यस्य नाम किं प्राधान्यता। यतोहि यथा दृश्यकाव्येषु अस्माकं सविधे कश्चन पक्षः यदि नाम संवाद माध्यमेन न्यूनः वर्तते अथवा तादृशः चमत्कारकारी न वर्तते, केवलम् अभिधाशक्त्या अभिधेयः वर्तते, तथापि यदि सः नटः सिद्धः अस्ति तदा सः नटः तादृशं वाच्य प्राधान्यं तादृशं संवादम् अपि स्वकीयेन अभिनयेन चमत्कारकारी कर्तुं शक्नोति। किन्तु यद् श्रव्यकाव्यं वर्तते तस्मिन् श्रव्यकाव्ये तु अभिनयस्य अवसरः न भवति। अतः श्रव्यकाव्येषु अवश्यम् एव कविः किं शब्दानां लालित्यं तेषां माधुर्यं तत्र प्रायः तादृशानि एव श्रव्यकाव्यानि श्रोतृवर्गैः प्रशंसायोग्यानि भवन्ति, येषु काव्येषु
नाम वैदर्भी रीतिः प्रामुख्यं भजते, यतोहि वैदर्भी रीति तादृशं विशिष्टं माधुर्यं धारयति यः श्रोतृवर्गं हठात् तेषां हृदयानि आवर्जयति। अतः काव्यकाराः विशेषतः ध्यानं यच्छन्ति यद् श्रव्यकाव्येषु वैदर्भी रीतेः प्राधान्यं स्यादेव। एतस्मादेव भवन्तः अनुभवन्ति यद् भवतां ज्ञानं भवति यद् कालिदासस्य यानि काव्यानि भवन्ति तेषु काव्येषु खण्डकाव्यं वा स्यात् महाकाव्यं वा स्यात् तेषु काव्येषु महाकाव्येषु वैदर्भी रीतेः प्राधान्यं भवति एव। अथ च एकम् अहं पद्यं स्मरामि कालिदासस्य यद् यस्य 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 श्रुतेः मया चर्चा कृता श्रव्यकाव्य माध्यमेन, तस्मिन् संदर्भे वर्तते। चिन्तयन्तु यद् यदा कालिदासः लिखति यदा लक्ष्मणः सीतां त्यक्तवान् घनान्ते वने सगर्भिणीं तां सीतां सघने वने यदा लक्ष्मणः परित्यक्तवान्, किं तदा तस्मिन् समये धरायाः पृथिव्याः एतद् कर्तव्यं नासीद् यद् तया यद् अनन्तरं कृतं स्वगर्भे तां सीतां सह नीतवती। तस्मिन्नेव समये यदा सा गर्भिणी सीता लक्ष्मणेन परित्यक्ता, तस्मिन्नेव समये कथं न सा धरित्री, सा धरा, सा पृथिवी स्वकीयां पुत्रीं स्वगर्भे स्थापितवती। यदि सा धरा स्वकीये गर्भे तां तस्मिन् समये स्थापयेत् तदा तस्याः कष्टं तत्क्षणमेव दूरं भवेत्। किमर्थम् एतद् न कृतवती? एतद् चिन्तनं श्रोतृवर्गस्य एतद् चिन्तनं स्यात्, तदा तस्य चिन्तनस्य समाधानं कथं करणीयम् एतत् समाधातुम् आचार्यः महाकविः कालिदासः स्वकीये रघुवंश महाकाव्ये कथयति यद् इक्ष्वाकुवंश प्रभवः कथं त्वां त्यजेत् अकस्मात् पतिरार्यवृत्तः इति क्षितिः संशयितेव तस्यै ददौ प्रवेशं जननी न तावत्। इक्ष्वाकुवंश प्रभवः कथं त्वां, रामः कथं त्वां त्यजेत्। कीदृशः रामः? इक्ष्वाकुवंश प्रभवः, यस्मिन् इक्ष्वाकुवंशे तादृशः महान्तः राजानः अभूवन्, येषां परंपरा, येषां महत् परंपरा अतीव विशाला समृद्धा वर्तते। यस्मिन् इक्ष्वाकुवंशे सः राजा स्वकीयाः पत्न्याः कृते वने विलापं कृतवान् स्यात्, तादृशे वंशे उत्पन्नः एषः रामः, इक्ष्वाकुवंश प्रभवः सः रामः कथं त्यजेत्। इक्ष्वाकुवंश प्रभवः कथं त्वां कथं त्यजेत्। त्वां नाम मैथिलीं, मिथिला नरेशस्य हृदयतनयां तादृशीं मृदुलां कोमलां कथं त्वां सीतां सह रामः त्यजेत्। एकैकं विशेषणम् अतीव विशिष्टं वर्तते। इक्ष्वाकुवंश प्रभवः कथं त्वां त्यजेत् अकस्मात्। यदि काचिद् क्लेश परंपरा समुन्नता स्यात्, काचिद् विघटन परंपरा समुन्नता स्यात्, तदा तु एकवारं शक्येत यद् सः त्यजेत्। किन्तु अकस्मात्
सर्वमपि सर्वमपि सामान्य रूपेण, सर्वमपि मृदु रूपेण, सर्वमपि प्रेम रूपेण जायमानमासीत्, तस्मिन् तस्मिन् समये अकस्मात् एकस्मात् सः कथम् इक्ष्वाकुवंश प्रभवः रामः त्वां तादृशीं त्वां हृदयवत्सलां तादृशीं त्वां कथम् एकस्मात् त्यजेत्। इक्ष्वाकुवंश प्रभव कथम त्वां त्यजेत् अकस्मात् पतिः आर्यवृत्तः, पतिः कथम त्यजेत्। पति नाम पाति इति पति, पाति इति पतिः यस्य यस्य रक्षा कर्म एव यस्य धर्म वर्तते, स्वकीयाः धर्मपत्न्याः रक्षा एव यस्य प्रमुखं कर्म वर्तते, तादृशः पतिः कथं स्वकीयां धर्मपत्नीं त्यजेत्। चिन्तयन्तु यद् बहवः तादृशाः पतयः भवन्ति यत् तथा भूता न भवन्ति, किन्तु एषस्तु आर्यवृत्तः, अतीव अतीव सज्जनः, अतीव उत्कृष्टचरितः वर्तते एषः रामः। तर्हि तादृशः आर्यवृत्तः पतिः इक्ष्वाकुवंश प्रभवः रामः कथं तादृशीं त्वाम् अकस्मात् त्यजेत्। इक्ष्वाकुवंश प्रभव कथम त्वां त्यजेत् अकस्मात् पतिरार्यवृत्तः इति क्षितिः संशयितेव तस्यै। क्षितिः धरित्री पृथ्वी संशयिता जाता, तस्य हृदये संशयः जातः यद् तादृशे महत्कुले उत्पन्नः आर्यवृत्तः महान् चरितः एषः पतिरूपेण स्थितः रामः अकस्मात् कथं त्वां त्यजेत् इत्यस्मिन् संशये एव इति क्षितिः संशयिता, इति क्षितिः संशयितेव तस्यै जनकात्मजायै सीतायै ददौ प्रवेशं जननी न तावत् तस्मिन् समये प्रवेशं न ददौ, जननी प्रवेशं न ददौ। जननी भवति खलु, जननी तस्मिन् समये प्रवेशं न ददौ। एषा एतत् एषा कल्पना वर्तते, एषा दिव्यता वर्तते श्रव्यकाव्यस्य। नाम अत्र न कश्चिद् अभिनयः अपेक्षितः, न काचिद् नटता अपेक्षिता। अत्र शब्दानां यत् चयनं वर्तते, भावानां यद् वर्णनं वर्तते, यस्याः वैदर्भीरीतेः वर्णनम् अत्र कृतं वर्तते, तादृशी सा रीतिः, सा वर्णना शक्तिः एव अत्र श्रव्यकाव्यतायाः दिव्यतां प्रदर्शयति। एतदेव अहं निर्दिष्टः यद् अन्तिमे समये, व्याख्यानस्य अन्तिमे समये छात्राणां प्रश्नोत्तराणि भविष्यन्ति। अतः एकवारं पुनः तस्य सारम् उक्त्वा अहं प्रश्नोत्तराय माध्यमं नाम उद्घाटयामि। तद् काव्यम् अस्माभिः चर्चितम् आप्रथमं काव्यं, तत्र शब्दः काव्यम्, अर्थः काव्यं, वाक्यं काव्यम् इति, किन्तु सर्वत्र शब्दार्थयोः प्राधान्यम् आसीदेव, शब्दार्थौ काव्यमिति। तदा तस्य काव्यस्य दृश्य श्रव्य इति भेदद्वयं जातं। दृश्य काव्यस्य एव अपरं नाम रूपकं वर्तते, यतोहि यस्मिन् रूपे तेन कविना तद् वर्णितं, तस्मिन् रूपे एव तस्य अभिनयद्वारा वर्णनीयं भवति, आरोपणं भवति। यतः तस्य दृश्यकाव्यस्य अपरं नाम रूपकं। रूपकं रूपकस्य 10 भेदाः, अनन्तरम् उपरूपकस्य 18 भेदाः। यत् श्रव्यकाव्यं तस्य अपरं नाम प्रबन्धकाव्यमपि भवति। प्रबन्धकाव्यस्य एव भेदः भवति। महाकाव्यं खण्डकाव्यं, महाकाव्यं रघुवंश महाकाव्यं किरातार्जुनीयं नैषधीचरितम् इत्यादयः, खण्डकाव्यं तु मेघदूतम् इत्यादयः भवन्ति। अनन्तरम् अस्माभिः चर्चा कृता तस्मिन् रूपके यद् नाटकं वर्तते, तस्मिन् नाटके रसस्य प्राधान्यं भवति, अतः रसविषयिणी अस्माभिः चर्चा कृता। रस्य विभाव अनुभाव व्यभिचारी संयोगाद् यः स्थायी भावः, सैव स्थायी भावः रसरूपेण परिणतो भवति।
अनन्तरं रस नवविधः भवति रसः। अनन्तरं मया उक्तं यद् यदि भवन्तः एतस्य दृश्यकाव्यस्य श्रव्यकाव्यस्य विशदरूपेण अध्ययनं कर्तुकामाः तर्हि साहित्यदर्पणस्य षष्ठः परिच्छेदः सः परिच्छेदः भवद्भिः सर्वैः पठितव्यः इति उक्त्वा अहं विरमामि। यदि भवन्तां प्रश्नाः भवेयुः तदा भवन्तः पृच्छन्तु इति। आचार्याः यदुवीर स्वरूप शास्त्री महाभागाः। प्रणामाः। भवदीया इयं कक्षा अत्यन्तं रमणीया अभूत्। इदानीं क्रमः अस्ति यदि छात्राणां जिज्ञासाः सन्ति तर्हि ते जिज्ञासाम् अत्र प्रकटयितुं शक्नुवन्ति। हस्तम् उत्थापयेत्, अहम् अन्म्यूट् करिष्यामि। सम्यक् फीड्बैक् आगच्छति। उत्कृष्टं व्याख्यानम् आचार्यैः प्रस्तुतम् इति अस्माकं शोधार्थी दीपक कुमारः कथयति। धीरज कुमारः हस्तम् उत्थापितवान्। पृच्छतु धीरज। हरि ओम्। हरि ओम्। वदन्तु। नमो नमः आचार्य। नमो नमः आचार्य। मम जिज्ञासा वर्तते यत् ध्वनि गुणीभूत व्यङ्ग्यत्वेन काव्यस्य भेदद्वयं विश्वनाथेन एव प्रतिपादितं न? काव्यस्य भेदद्वयं ध्वनिर्गुणीभूत व्यङ्ग्यम् इति विश्वनाथस्य एव मतं न? न तेन अधम काव्यस्यापि चित्रकाव्यस्यापि चर्चा कृता वर्तते। चित्रकाव्यस्य चर्चा विश्वनाथेन कृतं वा मम्मटेन कृतं? मम्मटेनापि कृतं वर्तते, विश्वनाथेनापि कृतं वर्तते, पंडितराजेन जगन्नाथेनापि कृतं वर्तते। किन्तु तत्र नामान्तराणि भवन्ति। चित्रकाव्यं शब्दचित्रं वाच्यचित्रमिति आचार्येण मम्मटेन स्वकीये काव्यप्रकाशे उक्तं वर्तते। किन्तु आचार्य तत्तु चित्रकाव्यस्य भेदद्वयं शब्दचित्रं वा अर्थचित्रं? तदेव किन्तु आचार्येण विश्वनाथेन मुख्य रूपेण यह ध्वनिभेदः तस्मिन् ध्वनौ एव मध्यम काव्यस्यापि किं प्रत्याहारः अथवा समाहारः कृतः वर्तते। अनन्तरं यद् अधम काव्यस्य वर्णनं कृतं वर्तते आचार्येण मम्मटेन, तस्य अधम काव्यस्य समाहारः आचार्येण विश्वनाथेन मध्यम काव्य रूपेण कृतं वर्तते। किन्तु तस्य निम्नता अधमता तु वस्तुतः वर्तते एव, नामान्तरेण स्यात् न वा इति विश्वनाथस्य पक्षः। आचार्याः तर्हि मम एका जिज्ञासा यत् साहित्यदर्पणे चतुर्थ परिच्छेदे प्रथमे एव श्लोके उच्यते काव्यं ध्वनिर्गुणीभूत व्यङ्ग्यं चेति द्विधा मतम् इति कस्य मतम्? तदेव कथयामि खलु। आचार्येण मम्मटेन काव्यप्रकाशे यद् भेदत्रयम् उल्लिखितं तस्यैव भेदत्रयस्य भेदद्वये आचार्येण विश्वनाथेन समाहारः कृतो वर्तते। किन्तु स्वरूपतः यः आचार्येण मम्मटेन उत्तम काव्यस्य मध्यम काव्यस्य यद् विभागः कृतः, सः उत्तम काव्य विभागः मध्यम काव्य विभागः आचार्येण विश्वनाथेन उत्तम काव्य विभागे समाहृतः। अनन्तरम् आचार्य मम्मटस्य किम् अधम काव्यता, सा अधम काव्यता आचार्येण विश्वनाथेन मध्यम काव्य रूपेण स्वीकृता वर्तते। किन्तु तस्य यद् लक्षणं वर्तते अथवा निम्नतायाः अधमतायाः तत्तु पारिभाषिक रूपेण वर्तते एव। अतः भेद यतोहि काव्यलक्षणे अपि भवान् पश्यति यद् आचार्येण मम्मटेन उक्तं तद्दोषौ शब्दार्थौ सगुणा काव्यं तदेव भिन्न रूपेण आचार्यः विश्वनाथः वाक्यरूपेण शब्दार्थौ किं शब्दार्थौ नाम वाक्यमेव। तर्हि शब्दार्थौ
इत्यस्य समाहारः यथा आचार्येण विश्वनाथेन वाक्यीकृतं तथैव आचार्यस्य मम्मटस्य भेदत्रयं तेन भेदद्वये समाहृतम् इति मम समाधानम्। आचार्य तर्हि अर्थात चित्रकाव्यस्य मध्यम काव्य अर्थात गुणीभूत व्यंग्य काव्ये एव अंतर्भाव। अंतर्भाव आचार्य विश्वनाथ मतेन। आम एवं अग्रिमे दृश्य श्रव्य भेदेन पृथक भेदद्वयम्। नहीं, अस्माभिः चर्चा यद् भवान् एतद् गुणीभूत व्यङ्ग्यस्य यत् चर्चां करोति तत्तु तस्य किं वर्णना भेदः स्वरूपतः दृश्यतः तु भवन्ति एव। श्रव्यकाव्ये अपि ध्वनिः गुणीभूत व्यङ्ग्यता स्यात्, दृश्यकाव्ये अपि भवेत्, श्रव्यकाव्ये अपि भवेत्। अतः तस्मिन् स्वरूप भेदे तस्य सम्मेलनं मा करोतु, तद् वर्णना भेदः वर्तते। नाम दृश्य काव्ये अपि एतेषां ध्वनेः गुणीभूत व्यङ्ग्यस्य निम्न अधम काव्यस्य व्यवहारः जायेत एव, श्रव्ये अपि जायेत एव। धन्यवादः। नेक्स्ट राखी झा वदतु। नमो नमः आचार्य। नमो नमः। भवता यदुक्तं काव्यलक्षणं रसगङ्गाधरकारेण यद् काव्यस्य लक्षणं कृतं वर्तते, यद् रमणीयार्थप्रतिपादकः शब्दः काव्यम्, एतत् वचनेन तु आशयः भवति यद् रमणीयार्थस्य प्रतिपादकः यः शब्दः स एव काव्यं। तर्हि यस्मिन् काव्ये शब्दस्य समावेशः भवेत्, अर्थस्य समावेशः न जातः, तत् किं काव्यं भविष्यति? न, भवती स्वयमेव उत्तरं यच्छति। भवती यदुक्तवती यद् रमणीयार्थ प्रतिपादकः शब्दः काव्यं, तर्हि आचार्येण जगन्नाथेन एतद् न उक्तं यत् शब्दः काव्यं, तेन शब्दस्य विशेषणं दत्तं वर्तते रमणीयार्थ प्रतिपादकः। तदेव वदामि रमणीयार्थ प्रतिपादकता नाम आप्रथमं किम् अर्थ शब्दे अर्थ प्रतिपादकता तु भवेदेव। सामान्यः घटपटादीनां ध्वनिमात्रकः शब्दकः काव्यं न स्यात्। तत्र अर्थस्य प्रतिपादकता तु शब्दे भवेदेव। अथ सामान्य अर्थ प्रतिपादकता यदि भवति तदा तादृशः शब्दः काव्यं भवति वा? सामान्य अर्थ न। तर्हि कीदृशः शब्दः? रमणीयार्थ प्रतिपादकः शब्दः काव्यं। नाम तस्मिन् तस्याम् अर्थ प्रतिपादकतायां रमणीयता तु स्यादेव। सा च रमणीयता अर्थ प्राधान्यतया एव आगच्छति। अतः अर्थ प्राधान्यता वर्तते, अर्थ प्राधान्यता भवेद् एव शब्दे। तादृशः रमणीयता रूपेण अर्थ प्राधान्येन युक्तः यः शब्दः, तादृशः सः शब्दः काव्यम् इति तस्य भावः। अतः तदेव अहं भवतीनां सर्वेषां प्रश्नानां पूर्वमेव उक्तवान् अस्मि यद् आचार्यैः भिन्न भिन्न प्रकारेण उक्तं वर्तते शब्दः काव्यम्, अर्थः काव्यं, शब्दार्थौ काव्यं, वाक्यं काव्यं। किन्तु सर्वेषु काव्यलक्षणेषु शब्दस्य अर्थस्य, कीदृशस्य शब्दस्य? विशिष्टस्य शब्दस्य, विशिष्टस्य अर्थस्य। सा च विशिष्टता गुणयुक्ततया स्याद्, अलङ्कारयुक्ततया स्याद्, रसात्मकतया स्याद् वा? तत्तु अत्येव सर्वेषु काव्यलक्षणेषु शब्दस्य, विशिष्ट शब्दस्य, विशिष्ट अर्थस्य युक्तता तु अस्ति एव। तद् दृष्टिकोणः भिन्नः वर्तते। यथा एकमेव चित्रं यदि कश्चन पूर्व पक्षतः नाम वामतः, दक्षिणतः, उपरितः, अधस्ततः यदि पश्यति चेत् स एव चित्रः, तदेव चित्रं भिन्न रमणीयार्थ प्रतिपादकः शब्दार्थो काव्यम् एवं कथं न उक्तम्? न, तद् पुनरुक्तिदोषः स्यात् खलु। पुनरुक्तिदोषः स्यात्, यतोहि न्यूनतया जायते। अस्तु, शब्दस्य यथा रमणीयार्थ प्रतिपादकः शब्दः उक्तं, शब्दार्थो तु एवं न उक्तम्। शब्दार्थो कथम् उच्येत?
उच्यते यत् शब्दार्थौ इति शब्दार्थौ यदि उच्येत तदा पुनरुक्ति दोषः जायेत यतो हि एकवारम् अर्थस्य उल्लेखः तेन कृतः रमणीयार्थ प्रतिपादकता इत्यस्मिन् शब्दे पुनरपि अर्थस्य यदा उल्लेखः क्रियेत तदा पुनरुक्ति दोषः जायेत अनन्तरं संशयोऽपि जायेत यद रमणीयार्थ प्रतिपादकतायाम् आगतः यः अर्थशब्दः वर्तते सः अर्थशब्दः किं वाचकः शब्दार्थो इत्यत्र यः अर्थः आगतः स च अर्थशब्दः किं वाचकः इति अतः संशय इत्यादीनां निवारणाय तद् साधुतरः प्रयोगः कर्तव्यः वर्तते रमणीयार्थ प्रतिपादकः शब्दः काव्यमिति। अस्तु नमो नमः। नमो नमः। आचार्येभ्यः भूरिशः धन्यवादाः। यदा खल्वहम् आचार्यान् पृष्टवान् अत्र भवदीया 25 दिनाङ्के कक्षा भविष्यति तदानीम् आचार्याः यात्रायाम् अभूवन्। अद्यैव मन्ये ते प्रातः अत्र प्राप्तवन्तः। आम् आम्। अतः अद्यैव आचार्यैः कक्षा गृहीता। तदर्थं वयम् आधमर्ण्यं प्रकटयामः आचार्यान् प्रति। किञ्च इयं कक्षा अत्यन्तं सहज सरल भाषया भवद्भिः अत्र उपस्थापिता। सर्वेपि शोधार्थिनः अनया कक्षया लाभान्विता इति वयं भावयामः। अन्ते च छात्रैः प्रश्नाः उत वा जिज्ञासाः कृताः। अमीषां जिज्ञासानां समाधानमपि भवद्भिः सुष्ठु व्यधायि इति पुनरपि कार्तज्ञं वयं विनिवेदयामः। आचार्येभ्यः भूयो भूयो धन्यवादः। अद्यतनी इयं कक्षा इदानीम् अत्रैव समाप्तिं याति। सर्वेभ्यः धन्यवादाः। भवतेपि धन्यवादाः अवसरकल्पितवद्भ्यः। अनन्तरं विश्वविद्यालये ये मम गुरवः वर्तन्ते तेभ्यः सर्वेभ्यः मम प्रणामाः, सादरं प्रणामाः विनिवेदयामि, प्रणामान् विनिवेदयामि। धन्यवादाः। नमो नमः। नमो नमः।